अथ गणपति अथर्वशीर्ष ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि, सत्यं वच्मि, अव त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोध्वार्तात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाग्ममय स्वं चिन्मयः, त्वं आनन्दमय स्वं ब्रह्ममय, त्वं सच्चिदानन्दादितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्व जगदिदं तत्त्वो जायते, सर्व जगदिदं तत्त्वस्थिष्ठति, सर्व जगदिदं तैलयमेष्वति, सर्व जगदिदं तै प्रत्येति। त्वं भूमिरापो नलो नीलौ नभा, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं स्थायत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्योऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो दायन्ति नित्यं, त्वं ब्रह्मा, त्वं विष्णु, त्वं रुद्र, त्वं इन्द्र, त्वं अग्नि, त्वं वायु, त्वं सूर्य, त्वं चन्द्रमास्त्वं ब्रह्म भूभुवस्वरो। गणादिपूर्वमुच्चारं वर्णादि तदनन्तरम् अनुस्वार परतर अर्ध ेन्दुलसितं तारेण रुद्धम् एतत्त्व मनुष्यरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वार शान्तरूपं बिन्दुरूतररूपं नादसन्धानं संहितासन्धि शेषा गणेश विद्या गणकरुचि निश्चित गायत्री छन्दः गणपतिर्देवता ओं गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणीं रदाञ्च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितम् आविर्भूतं च सुष्टयादौ प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिना वर। ओं नमो व्रातपते, नमो गणपते, नमो प्रमथपते, नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतद् अथर्वशीर्षयोदिते स ब्रह्म भूयाय कल्पते, स सर्वविघ्ने बाध्यते, स सर्वत सुखमेधते, स पञ्च महापापा प्रमुच्यते। सायं धियानो दिवस कृतं पापं नाशयति, प्रातर धियानो रात्रि कृतं पापं नाशयति, साय प्रातः पयुज्जानो अपापो भवति, सर्वात्रा धियानो पविघ्नो भवति, धर्मार्थ काम मोक्षं च विन्दति। इदम् अथर्वशीर्षाय न देयं यो यदि मोहा दास्यति, स पापीयान् भवति, सहस्रावर्तनात् यं यं कामधिते तं तमनेन साधयते। अनेन गणपतिम् अभिषिञ्चति, स वाग्मी भवति, चतुर्थ मनश्च जपति, स विद्यावान् भवति। इति अथर्ववर्ण वाक्यं ब्रह्माद्यावरणं विधातन विभेति कदाचनेति। यो दुर्वा कुरेरजति स वश्यो वणोपमो भवति, यो लाजेर्यजति स यशोवान् भवति, स मेघावान् भवति, यो मोदक सहस्रेण यजति स वांछित फलमवाप्नोति, स साज्य समीर्भिर्यजति स सर्वं लभते, स सर्वं लभते। अष्टो ब्राह्मणाना समग्रहयित्वा सूर्य वर्चस्वी भवति, सूर्यग्रहे महानदा प्रतिमा सन्निधौ वा जत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते, स सर्वविद् भवति, स सर्ववित् भवति। य एवं वेदम् इत्युपनिषद अथर्ववेद्य गणपति उपनिषद समाप्तम्।